ॐ श्री परमात्मने नमः। अथ श्री विष्णु पंचायुधस्तोत्रम्। पुरःसहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं स्विराद्विषां प्राणविनाशि विष्णुः चक्रं सदाहं शरणं प्रपद्ये। विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिर्दानवदर्पहन्ता तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये। हिरण्मयीं मे रुसमानसारां कौमुदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमीष्टां गदां सदाहं शरणं प्रपद्ये। यज्जानिनादश्रवणसुराणां चेतांसि निर्मुक्तभयानि सद्य भवन्ति दैत्या शनिवाणवर्षि सारं सदाहं शरणं प्रपद्ये। रक्षोऽसुराणां कठिनोग्रकण्ठा छेदाक्षरच्छोणितदिग्धधारम् तं नन्दकं न महरेः प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये। इमं हरेः पञ्चमहायुधानां तवं पठेद्यो नुदिनं प्रभाते समस्तदुःखानि सद्यः पापानि नश्यन्ति सुखानि सन्ति। वने रणे शत्रुजलाग्निमध्ये यदृच्छयापास्तु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत्कृतसर्वरक्ष्यः। जले रक्षतु वाराहः थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः। पुरःसहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं स्विराद्विषां प्राणविनाशि विष्णुः चक्रं सदाहं शरणं प्रपद्ये। विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिर्दानवदर्पहन्ता तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये। हिरण्मयीं मे रुसमानसारां कौमुदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमीष्टां गदां सदाहं शरणं प्रपद्ये। यज्जानिनादश्रवणसुराणां चेतांसि निर्मुक्तभयानि सद्य भवन्ति दैत्या शनिवाणवर्षि सारं सदाहं शरणं प्रपद्ये। रक्षोऽसुराणां कठिनोग्रकण्ठा छेदाक्षरच्छोणितदिग्धधारम् तं नन्दकं न महरेः प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये। इमं हरे पञ्चमहायुधानां
च महायुधानां तवं पठेद्यो नुदिनं प्रभाते समस्तदुःखानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छयापास्तु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् कृतसर्वराक्ष्यः जले रक्षतु वा राहः फले रक्षतु वा मनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः पुरःसहस्रारशिखाति तीव्रं सुदर्शनं भास्करकोटितुल्यं स्विराद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिर्दानवदर्पहन्ता तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मे रुसमानसारां कौमुदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमीष्टां गदां सदाहं शरणं प्रपद्ये यज्जानिनादश्रवणः सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्या शनिवाणवर्षि सारं सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठा छेदाक्षरच्छोणितदिग्धधारं तं नन्दकं न महरेः प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये इमं हरेः पञ्चमहायुधानां तवं पठेद्यो नुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छयापास्तु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् कृतसर्वराक्ष्यः जले रक्षतु वा राहः फले रक्षतु वा मनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः पुरःसहस्रारशिखाति तीव्रं सुदर्शनं भास्करकोटितुल्यं स्विराद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिर्दानवदर्पहन्ता तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मे रुसमानसारां कौमुदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमीष्टां गदां सदाहं शरणं प्रपद्ये यज्जानिनादश्रवणः सुराणां
चेतांसि निर्मुक्तभयानि सद्य भवन्ति दैत्या शनिवाणवर्षि सारं सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठा छेदाक्षरच्छोणितदिग्धधारं तं नन्दकं न महरेः प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये इमं हरेः पञ्चमहायुधानां तवं पठेद्यो नुदिनं प्रभाते समस्तदुःखानिभयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया पास्तु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत्कृतसर्वराक्ष्यः जले रक्षतु वाराहः थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः पुरःसहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं स्विराद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिर्दानवदर्पहन्ता तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मे रुसमानसारां कौमुदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमीष्टां गदां सदाहं शरणं प्रपद्ये यज्जानिनादश्रवणः सुराणां चेतांसि निर्मुक्तभयानि सद्य भवन्ति दैत्या शनिवाणवर्षि सारं सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठा छेदाक्षरच्छोणितदिग्धधारं तं नन्दकं न महरेः प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये इमं हरेः पञ्चमहायुधानां तवं पठेद्यो नुदिनं प्रभाते समस्तदुःखानिभयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया पास्तु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत्कृतसर्वराक्ष्यः जले रक्षतु वाराहः थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः पुरःसहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं स्विराद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिर्दानवदर्पहन्ता
तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये। हिरण्मयीं मे रुसमानसारां कौमुदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमीष्टां गदां सदाहं शरणं प्रपद्ये। यज्जानिनादश्रवणसुराणां चेतांसि निर्मुक्तभयानि सद्य भवन्ति दैत्या शनिवाणवर्षी सारं सदाहं शरणं प्रपद्ये। रक्षोऽसुराणां कठिनोग्रकण्ठा छेदाक्षरच्छोणितदिग्धधारं तं नन्दकं न महरेः प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये। इमं हरेः पञ्चमहायुधानां तवं पठेद्यो नुदिनं प्रभाते समस्तदुःखानिभयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति। वने रणे शत्रुजलाग्निमध्ये यदृच्छया पास्तु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत्कृतसर्वराक्ष्यः। जले रक्षतु वाराहः थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः। पुरःसहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं स्विराद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये। विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिर्दानवदर्पहन्ता तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये। हिरण्मयीं मे रुसमानसारां कौमुदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमीष्टां गदां सदाहं शरणं प्रपद्ये। यज्जानिनादश्रवणसुराणां चेतांसि निर्मुक्तभयानि सद्य भवन्ति दैत्या शनिवाणवर्षी सारं सदाहं शरणं प्रपद्ये। रक्षोऽसुराणां कठिनोग्रकण्ठा छेदाक्षरच्छोणितदिग्धधारं तं नन्दकं न महरेः प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये। इमं हरेः पञ्चमहायुधानां तवं पठेद्यो नुदिनं प्रभाते समस्तदुःखानिभयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति। वने रणे शत्रुजलाग्निमध्ये यदृच्छया पास्तु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत्कृतसर्वराक्ष्यः। जले रक्षतु वाराहः थले रक्षतु वामनः
अटव्यां नारसिंहश्च सर्वतः पातु केशवः अटव्यां नारसिंहश्च सर्वतः पातु केशवः इति श्रीपञ्चायुधस्तोत्रम् सम्पूर्णम्।